शिवाय। ॐ महेश्वराय। ॐ शम्भुवे नमः। ॐ पिनाकिने नमः। ॐ शशिरेखाय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कवर्धने नमः। ॐ नीलालोहिताय नमः। ॐ शङ्कराय नमः। ॐ स्थूलपाणिये नमः। ॐ कटग्निने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिविष्ठाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवचलाय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कौमार्ये नमः। ॐ अन्धकासुरसुदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधिये नमः। ॐ भीमाय नमः। ॐ परुहस्ताय नमः। ॐ मृगप्राणिये नमः। ॐ जडाधराय नमः। ॐ कैलासवासिने नमः। ॐ कविचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ शङ्काय नमः। ॐ मुषभारुडाय नमः। ॐ भस्मतूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ सर्वमायाय नमः। ॐ त्रयमूर्तये नमः। ॐ अश्विन्राय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ अभिष्टे नमः। ॐ यज्ञमायाय नमः। ॐ सोमाय नमः। ॐ पञ्चमकर्ताय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणानदाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरीतिसे नमः। ॐ दुरन्धराशाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ हनघ्वाय नमः। ॐ भजङ्गभूषणाय नमः। ॐ भार्गवाय नमः। ॐ गिरिध्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कुतिवासे नमः। ॐ पुरातमे नमः। ॐ भगवते नमः। ॐ रमाधिपायाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मधन्वे नमः। ॐ जगद्विपिने नमः। ॐ जगद्दुर्गवे नमः। ॐ वामकेशवाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविग्रहाय नमः। ॐ रुद्राय नमः। ॐ भूतपते नमः। ॐ स्थानवे नमः। ॐ मयूर्भधन्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरमेशे नमः। ॐ अजाय नमः। वासविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपते नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्यमायाय नमः। ॐ हर्ये नमः। ॐ पुष्पाबिन्ते नमः। ॐ अव्यग्रहाय नमः। ॐ दक्षहराय नमः। ॐ हराय नमः। ॐ भगवतनेत्रविदे नमः। ॐ अव्यकर्ताय नमः। ॐ सहस्रसाक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय।